पूर्वाध्याय भवद्भक्तिः समीक्षां प्रस्तौमि। विद्यालयस्य प्राचार्यः शिक्षकः तथैव मया सह अभ्यासं कृतवन्तः पुरातन छात्रस्य भगिन्यः च। सर्वप्रथमं वयं वन्दे मातरं गीतं गायामः स्वदेशं पूजयामः। श्लोक गुरुब्रह्मा गुरुविष्णु गुरुदेवो महेश्वरः गुरुदेवो महिमा गायामः गुरुस्य वन्दनं कुरु। स्तुति या कुंदे विसारहार भवना एवं श्वेतः कमलं विराजमान सरस्वती देवीस्य आराधना कृतवन्तः। प्रार्थना दयाकर्ता भक्तिकार एतस्य प्रार्थनां दयादान वर्तनस्य प्रतिरेकं मूल्यं ज्ञातुं भजन हरितारा नाम से हजार एवं भजन हरिनाम अनेक कस्य स्वरूपं तं ज्ञायतुं ज्ञातुं विदति। सुविचार आयुष्य भगिन्यः यस्य सुविचार प्रदर्शितः सः सुसंस्कृतं प्रदर्शयामि। समाचार पूजा भगिन्यः यस्य समाचार प्रदर्शितः